श्री शनैश्चर षोडशनाम स्तोत्रम्। क्रोडः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गी ग्रहनायकः अब्राह्मणः कूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रोडः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गी ग्रहनायकः अब्राह्मणः कूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रोडः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गी ग्रहनायकः अब्राह्मणः कूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रोडः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गी ग्रहनायकः अब्राह्मणः कूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रोडः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गी ग्रहनायकः अब्राह्मणः कूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रोडः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गी ग्रहनायकः अब्राह्मणः कूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रोडः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गी ग्रहनायकः अब्राह्मणः कूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रोडः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गी ग्रहनायकः अब्राह्मणः कूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रोडः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गी ग्रहनायकः अब्राह्मणः कूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रोडः शनैश्चरो मन्दः छाया हृदयनन्दनः। मार्तण्डजस्तथा सौरिः पातङ्गिग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गिग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गिग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गिग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गिग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गिग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गिग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गिग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गिग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पातङ्गिग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा शौरिः पातङ्गी ग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा शौरिः पातङ्गी ग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा शौरिः पातङ्गी ग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा शौरिः पातङ्गी ग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा शौरिः पातङ्गी ग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा शौरिः पातङ्गी ग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा शौरिः पातङ्गी ग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा शौरिः पातङ्गी ग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा शौरिः पातङ्गी ग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने। विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः। मार्तण्डजस्तथा सौरिः पातङ्गीग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः। कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने। विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। क्रूरः शनश्चरो मन्दः छाया हृदयनन्दनः। मार्तण्डजस्तथा सौरिः पातङ्गीग्रहनायकः। अब्राह्मणः क्रूरकर्मा नीलवस्त्राजनद्युतिः। कृष्णो धर्मानुजः शान्तः शुष्को दर्वरप्रदः। षोडशैतानि नामानि यः पठेच्च दिने दिने। विषमिस्तोऽपि भगवान् सुप्रीतस्तस्य जायते। इति श्री शनैश्चर षोडशनाम स्तोत्रं सम्पूर्णम्।